श्रीकृष्णलहरीस्तोत्रं कदा बृन्दारण्ये विपुलयमुनातीरपुलिने चरं तं गोविन्दम् हलधरसुदामादिसहितम् अहो कृष्णस्वामिन् मधुरमुरलीमोहनविभो प्रसी निमिषमिव नेष्यामि दिवसान् कदा कालिन्दीयैहरिचरणमुद्राङ्किततटैः स्मरन् गोपीनाथं कमलनयनं ससस्मितमुखम् अहो पूर्णां भक्तै कललना प्रसीदेति क्रोशन् मिवनिष्यामि दिवसान् कदाचित् केलं तं गोपतनये कुतश्चित् सम्प्राप्तं किमपि भयदं हरविभो अये राधे किं वा हरसिरसिके कञ्चुकयुगं प्रसीदेति क्रोसन्निमिषमिव नेष्यामि दिवसान् कदाचित्कोपीनां हसितचकितं स्थितं गोपी बृन्दे नटमिव नटं तं सुललितं सुराधीसं सर्वैः स्तुतपदमिमं श्रीहरिमिति प्रसीदेति क्रोशन्निमिषमिवनेष्यामि दिवसान् कदाचित् स्वच्छायाश्रितमभिमहान्तं यदुपतिं समाधिस्वच्छायां चलैव विलोलोकैकमकरम् ये भक्तोदाराम्बुजवदनन्दस्य तनया प्रसीदेति क्रोसन्निमिषमिवनिष्यामि दिवसान् कदाचित्कालिन्द्यां तटतरुकदम्बे स्थितमिमं स्मयं तं साकूतं हृतवसनगोपीस्तनतटम् अहो सेक्रानन्दाम्बुजवदन गोवर्धनधरम् प्रसी सन्निमिषमिवनिष्यामि दिवसान् कदाचित् कान्तारे विजयसकमिष्टं नृपसुतम् वदन्तं पार्थेन्द्रं नृपसुतसखे बन्धुरिति च भ्रमन्तं विश्रान्तं श्रितमुरलिरम्यं हरिमिमम् प्रसीदेति क्रोशन्निमिषमिव नेष्यामि दिवसान् कदा द्रक्ष्ये पूर्णं पुरुषममलं पङ्कजदृशम् अहो विष्णो योगिन् विभो। दयां कर्तुं दीने परमकरुणार्थे समुचितम् ीदेति क्रोषन्निमिषमिव नेष्यामि दिवसान् इति वासुदेवानन्दसरस्वती कृता श्रीकृष्णलहरीस्तोत्रं सम्पूर्णम्